ഓം ശ്രീ ഗണേശാരദാഗുരുഭ്യോ നമ അമ്മേ നാരായണ ഭദ്രേ ലക്ഷ്മ അമ്മേ നാരായണ ദീന ഭദ്രേ ഭദ്രീനാരായണ ഓം ശ്രീ മഹാദേവീ നമ അഥ ചതുർദശകം ഭരദ്വാശ്രമ പ്രവേശം രാജപുരാശീലകോസലേഷോധനിഷ്ടോ ധ്രുവസന്ധി ന ആംബ്രി അസിയ മനോരമാചാ ലീലാവരീ ചേരിദൃാ മനോരമാസുദർശനാഖ്യം കുമാരകം ശത്രുജിതം ച സന്യാ संवर्धय सो मृगया विहारी वने नृपोहा वृत्तम् विचिन्दयन् राजकुलस्य वृत्तं तज्ज्येष्ठपुत्रस्य सुदर्शनस्य राजाभिषेकाय गुरुर्वसिष्ठः चकारमन्त्रं सलिबे समेतः मादा शत्रुजिदो युधाचीत् अभीत्य सद्योमिद वीर्यशाली राज्ये स्वदौहित्रमिहाभिषिक्तं कर्तुं कुबुद्धि कुरुते मनोरमाया अभिवीरसेनः पिताभ्युपेत्या सुरुरोद तस्य यत्नं बलि स्व स्वसुधा एकैकबुद्धि एक खलु तावबोधां कृत्वा विवादं च तदो न बहुदो घोरं रणं चक्रदुरिद्धरोषो युधाचिता तत्र तु वीरसेनो दैवाद् हदोऽभोधरिणा करीवा राज्येऽभिषिक्तखलु शत्रुजिल्स बालस्ततोऽयं ऋ ऋभुवद्युधा चेत् दौहित्र्यराजं सुखमेकनाथः शशासवज्जीव दिवं महेशी हत्योक्विदुष्टाभिमृदेरनाथा विधाविदल्लाभिदमन्त्रियुक्ता भी ययो ययोभरद्वाजमुनिं शरण्यम् तपो निधिर्दीनजनानुगम्बी ज्ञात्वा मुनिष्टां ध्रुवसन्धिपत्नीम् उवाच वल्सेवस निर्भयैव तपो वनीत्रा सुशुभं तवीरी अत्पोऽपि पेच्छो न रिपुर्नरोगोऽप्येवं स्मरन्नाशु नभो युधाचितं हर्षेः भाशमं मन्त्रिवरेण सागम् न मानिदस्तेन तपस्विना सा मनोरमं नैव सुतं च लेभे प्रहर्तुकामोऽपि मुनिं स मन्द्री वाजानुवृत्तश्रुतकौशिकोऽभूर एवं मुनिस्थां ससुतां रक्ष भीतोऽस्मि संसारयुधाचितोऽहम् നമേ സഹായസ്തി ത്വ സനൂപുരം തേ ശം നമേ ഭരദ്വാസമ പ്രവം നമ ചതുർദശകം ഓം ശ്രീ മഹാദേവ നമോ നമ